ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु मत्वर्थीयप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ अस्माभिः षष्ट्यादेश्चासङ्ख्यादेः इति सूत्रस्य उदाहरणानि साधितानि। तत्र षष्ट्यादेः तत्र तमड् भवति, अपि च तत्र षष्टि सप्तति इत्यादिभ्यस्तु नित्यतया तमड् भवति, परन्तु एकषष्टि इत्यादिभ्यस्तु तमड् विकल्पेन भवति इति तत्र उक्तम्। अतः षष्टितमः इति रूपं साधितम्। एवमेव सप्ततितमः, अशीतितमः, नवतितमः इत्यादीनि अपि भवन्ति इति भावः। सङ्ख्यादेस्तु विंशत्यादिभ्यस्तमडन्यत्र स्याम् इति विकल्पः एव इति तत्र उक्तम्। अतः एकषष्ठः, एकषष्टितमः, एकषष्टः, एकषष्टितमः इति रूपद्वयं तत्र अस्माभिः साधितम्। अन्यानि अपि रूपाणि भवन्ति, तानि अपि गतपाठे चर्चितानि। ततः अग्रे सूत्रं तत्र पठितं मतौ च सूक्तसाम्नोः इति। तत्र मत्वर्थे च प्रत्ययः भवति। सूक्ते वाच्ये सामनि च वाच्ये इति तस्य अर्थः अस्माभिः दृष्टः। तत्र अच्छावाकशब्दः अस्मिन् इति अच्छावाकीयं सूक्तम्, अर्थात् अच्छावाकीयम् इति उदाहरणं तत्र अस्माभिः साधितम्। वारवन्तीयं साम, वारवन्तशब्दः यस्मिन् तत् साम वारवन्तीयम् इति भवति इति चापि तत्र पठितम्। तदनन्तरम् अध्यायानुवाकयोर्लुक् इति सूत्रं पठितम्। नाम मत्वर्थस्य छस्य नाम छ प्रत्ययस्य तत्र अध्यायार्थे अथवा अनुवाकार्थे गम्यमाने तस्य लुक् भवति इति भावः। तत्र अग्रे उक्तं यत् अदेव ज्ञापकात् छ प्रत्ययः भवति इति। यतः सूक्तसाम्नोः एव अर्थयोः छ प्रत्ययः उक्तः आसीत्, परन्तु अध्यायानुवाकयोः अपि एतत् सूत्रारम्भसामर्थ्यात् सः छ प्रत्ययः ज्ञातव्यः इति अस्माभिः दृष्टं। तदनन्तरं तत्र विधानसामर्थ्यात् च विकल्पेन लुक् इति उक्तम्। तदनन्तरं तत्र रूपद्वयं साधितं। लुकः पक्षे गर्दभाण्डः इति, अलुकः पक्षे च प्रत्यये सति गर्दभाण्डीयः इति प्रयोगः च तत्र साधितः। ततः तत्र अग्रे सूत्रम् अस्माभिः पठितं विमुक्तादिभ्योऽण् इति। तत्र मत्वर्थे अण् स्यात् अध्यायानुवाकयोः इति अर्थः तस्य दृष्टः। तत्र विमुक्तशब्दः अस्मिन् अस्ति इति वैमुक्तः अध्यायः अथवा अनुवाकः, एवमेव दैवासुरः अध्यायः अनुवाकः वा इति उदाहरणं तत्र अपरमपि अस्माभिः साधितं। ततः तत्र गोषदादिभ्यो उन् इति अग्रिमं सूत्रं पठितं। तत्र मत्वर्थे अध्यायानुवाकयोः गोषदादिगणे पठितेभ्यः शब्देभ्यः उन् इति प्रत्ययः भवति। गोषदकः, इषयत्वकः इति रूपद्वयं तत्र साधितं। तदनन्तरं तत्र कुशलः पथः इति सूत्रं पठितं। पथिन् इत्यस्मात् शब्दात् तत्र कुशलः इत्यस्मिन् अर्थे उन् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। पथिकुशलः पथकः इति रूपं तत्र अस्माभिः साधितं।
ततश्च तत्र आकर्षादिभ्यः कन् इति सूत्रान्तरम् अग्रे अस्माभिः पठितम्। आकर्षे कुशलः नाम आकर्षादिगणे पठितेभ्यः शब्देभ्यः तत्र अध्यायानुवाकयोः वाच्ययोः कन् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। आकर्षे कुशलः आकर्षकः इति। ततः आकर्षादिभ्यः इति रेफरहितः मुख्यः पाठः भवति इति तत्र उक्तं मूले। अतः आकषः निकषः इति वस्तुतः उदाहरणमत्र भवति इति ग्रन्थकारस्य अभिमतम्। इति एतावान् विषयः अस्माभिः गतपाठे पठितः। अयञ्च तत्र मत्वर्थीयप्रकरणस्य अस्य चतुर्थः पाठः सम्पन्नः। अधुना तावत् तत्र मत्वर्थीयप्रकरणस्य अस्य अग्रे पञ्चमः पाठः आरब्धः भवति। अस्य पञ्चमस्य पाठस्य नाम आरम्भे अस्माभिः अग्रे सूत्रं पठ्यमानं वर्तते। तच्च सूत्रं वर्तते एवं धनहिरण्यात् कामे इति। तत्र धनहिरण्यात् इति एकं पदं भवति। इदं पदं पञ्चमी विभक्तेः एकवचनान्तं भवति। समीचीनम्। ततः कामे इति द्वितीयं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं च तत्पदं भवति। धनञ्च हिरण्यञ्च धनहिरण्यन् समाहारद्वन्द्वः तत्र भवति। तस्मात् धनहिरण्यात् इति। ततः कामे कामे इति सप्तम्यन्तं भवति इति उक्तमेव। व्याख्याता कथयति तत्र इत्यनुवर्तते। नाम तत्र कुशलः पथः इत्यस्मात् तत्र इत्यस्य अनुवर्तनं भवति इति भावः। किञ्च आकर्षादिभ्यः कन् इत्यस्मात् सूत्रात् कन् इत्यपि अनुवर्तते। सम्यक्। ततः सूत्रार्थः उच्यते व्याख्यात्रा पश्यन्तु। धनशब्दात् हिरण्यशब्दाच्च नाम धन इत्यस्मात् शब्दात् हिरण्य इत्यस्मात् च शब्दात् सप्तम्यन्तात् कमी वाच्य कमी इति अस्ति। वस्तुतः कामे इति वक्तव्यम्। अतः तत्र इदं यतः सूत्रे एव साक्षात् तत्र कामे इत्युक्तं खलु। अतः कामे इत्येव तत्र वक्तुम् उचितम् इति तत्र अस्माभिः अवधेयम्। आम्, तर्हि यतः कुतः नाम कम् इति शब्दः कोऽपि नास्ति खलु। कम् इति धातुः वर्तते। कम् इति धातोः काम इति शब्दः सिद्धः भवति सत्यं। कमिवाच्येन कथं तथा उच्यते। तत्र कामे इति वक्तव्यं। कामे वाच्ये। सम्यक्। तस्य कामशब्दस्य अर्थः अपि मूले उक्तः वर्तते साक्षात्। पश्यन्तु किमुक्तं। कामः इच्छा। कामो नाम इच्छा। ततः उच्यते धनः कामः धनकः देवदत्तस्य इति। धनको देवदत्तस्य। एवं किल। यतः अत्र कन् कन् इति अनुवर्तते इत्युक्तमेव। समीचीनम्। अतः विग्रहः इत्थं धनः कामः धनकः देवदत्तस्य। नाम देवदत्तः यः वर्तते तस्य धने इच्छा वर्तते। धने इच्छावान् देवदत्तः वर्तते इति भावः। व्याख्याता कथयति कामः इच्छा इति। तदनन्तरं कथयति न तु कामयिता। न कामयिता कामः न, परन्तु इच्छा एव तत्र कामः। कुतः व्याख्यानात्। नाम व्याख्यानात् एतादृशः अर्थः अत्र स्वीक्रियते इति भावः। एवं किल। तर्हि धनशब्दात् कन् प्रत्ययः भवति। धनक सुप्रत्ययः धनकः इति रूपं सिद्धं भवति।
एवमेव हिरण्यं हिरण्ये तत्र इच्छा, तत्र एवं खलु, तत्र पूर्वं विग्रहः कृतः धने कामः यस्य, एवमेव हिरण्ये कामः यस्य, एवं रीत्या। यतः सप्तम्यन्तादेव अत्र प्रत्ययः वक्तव्यः। तत्र इति अनुवर्तते, अतः समीचीनम्। अतः धने नैव, हिरण्ये कामः यस्य सः हिरण्यकः भवति। हिरण्यकामः, हिरण्यकः देवदत्तस्य, नैव हिरण्यकामः यस्य सः तत्र हिरण्यकः न भवति, परन्तु हिरण्यकामः हिरण्यकः भवति। नाम हिरण्ये इच्छाविशेषः हिरण्यकः इति भावः। अतः हिरण्यकः देवदत्तस्य, एवं रीत्या तत्र इदमपि उदाहरणं साक्षात् गत उदाहरणवदेव अस्माभिः ज्ञातव्यम्। समीचीनं। ततः अस्मिन् सूत्रे तु एतावानेव विशेषः अस्ति। अग्रे सूत्रम् अत्र उच्यते, अग्रिमं च सूत्रं वर्तते एवं स्वाङ्गेभ्यः प्रसिते इति। तत्र द्वे पदे स्तः। स्वाङ्गेभ्यः इति पञ्चम्यन्तम् एकं पदं भवति, प्रसिते इति च द्वितीयं पदं भवति। प्रसिद इति शब्दस्य सप्तम्यन्तं पदं भवति तत्। एवं खलु। तत्र स्वकीयानि अङ्गानि अथवा स्वानि अङ्गानि स्वाङ्गानि भवन्ति। स्वानि अङ्गानि स्वाङ्गानि तेभ्यः स्वाङ्गेभ्यः, एवं रीत्या विग्रहः तत्र ज्ञेयः। प्रकृते आकर्षादिभ्यः कन् इत्यस्मात् कन् इत्यनुवर्तते। व्याख्यातः कथयति तत्र इत्यनुवर्तते, नाम तत्र कुशलः पथः इत्यस्मात् तत्र इत्यस्य अनुवर्तनं भवति। अतः सप्तम्यन्तादेव प्रत्ययः भविष्यति इत्यपि अत्र स्पष्टम् इति अत्रापि स्पष्टम्। सम्यक्। अग्रे कथयति स्वाङ्गेभ्यः सप्तम्यन्तेभ्यः प्रसिदे अर्थे कन् स्यात् इत्यर्थः। प्रसिदे अर्थे तत्र कन् इति प्रत्ययः भवति इति तस्य अर्थो भवति इति भावः। अग्रे उच्यते प्रसितः उत्सुकः, प्रसितः नाम उत्सुकः भवति इति भावः। एवं खलु। तर्हि तत्र उदाह्रियते केशेषु प्रसितः केशकः, केशेषु उत्सुकः केशकः भवति। केशशब्दात् अत्र कन् प्रत्ययः भवति, स क अवशिष्यते। केशक सुप्रत्ययः सस्य ऋत्वविसर्गे सति केशकः इति रूपं सिद्धं भवति। कोऽर्थः वस्तुतः केशेषु उत्सुकः नाम कोऽर्थः इति चेत् तद्रचनायां तत्पर इत्यर्थः। नाम केशरचना कीदृशी तत्र व्याख्यातः कथयति तद्रचनायाम् इति वेण्यादिग्रथने इत्यर्थः। केशानां रचना वेण्याः निर्माणेन सम्भवति, अथवा तत्र विविधरीत्या सीमन्तादि निर्माणद्वारा केशसन्निवेशविशेषः यः भवति तादृशः अपि, तादृशकर्मणि यः उत्सुकः भवति, तस्य निर्माणे उत्सुकः भवति, केशाकृतिविशेषनिर्माणे यः उत्सुकः भवति, सः केशकः भवति। स्त्रियां केशिका इत्थं भवेत् खलु, केशिका इति भवेत्। अग्रे व्याख्यातः कथयति अत्रैव अर्थे अस्य साधुत्वं व्याख्यानादिति भावः। नाम अस्मिन् अर्थे एव अस्य प्रयोगस्य साधुत्वं वर्तते। कस्मिन् अर्थे? नाम वेण्यादिग्रथने अथवा तद्रचनायां यः तत्परः भवति। केशाः च स्वाङ्गभूताः सन्ति एव। एवं खलु। स्वाङ्गाचोपसर्जनादसंयोगोपधात् इत्यत्र स्वाङ्गशब्दविषये अस्माभिः विस्तरेण पठितञ्च पूर्वमपि। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रम् अत्र वर्तते, तत् सूत्रं वयं पठामः। सूत्रम् एवं वर्तते
उदराट्ठकाद्यूने इति। तत्र उदरात् इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। ठक् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। तृतीयं पदं भवति आद्यूने इति। तत्पदं सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति, आद्यूने। सम्यक्। प्रकृतसूत्रं प्रति तत्र कुशलः पथः इत्यतः तत्र इति अनुवर्तते। ततश्च स्वाङ्गेभ्यः प्रसिदे इत्यस्मात् सूत्रात् प्रसितः इति अनुवर्तते, प्रसिदे इत्यपि अनुवर्तते। तद् अतः व्याख्यातः कथयति तत्र प्रसिद इत्यनुवर्तते। अपि च तद्धिताः नाम प्रत्ययः परश्च तद्धिताः ज्ञानप्रातिपदिकात् इति एतत् समर्थानां प्रथमात् वा इत्येते सर्वेपि अत्र लभ्यन्ते। समीचीनं। व्याख्यातः कथयति सप्तम्यन्तात् उदरशब्दात्, सप्तम्यन्तं यत् सप्तम्यन्तः यः उदरशब्दः वर्तते तस्मात् तत्र कथयति अग्रे आद्यूने प्रसिते अर्थे, तत्र मध्ये पूर्णविरामस्य अपेक्षा नास्ति, यथा अग्रिमवाक्येन सह सम्बन्धः अस्ति इति कृत्वा खलु। तर्हि एकवाक्यतयैव एतद् पठ्यते तर्हि बोधः जायेत इति। सप्तम्यन्तात् उदरशब्दात् आद्यूने ग्रसिते अर्थे ठगित्यर्थः। इति अभिप्रेत्य आद्यूनशब्दं विवृण्वन् आह, नाम आद्यूनशब्दस्य अर्थः कः भवति इति आह इति कथयति। तत्र अविजिगीषा इति मूले पश्यन्तु, उक्तं खलु। तत्र अविजिगीषादौ ठक् स्यात् कनोपवादः, एवं खलु। अविजिगीषौ, अजिविगीषादौ इति न, अविजिगीषौ। विजिगीषा, विजेतुम् इच्छा, विजिगीषा, न विजिगीषा, अविजिगीषा। वस्तुतः अविजिगीषुः अत्र विवक्षितः वर्तते, तस्य सप्तम्यन्तम्। अविजिगीषौ नाम विजेतुम् इच्छा नास्ति यस्य सः अविजिगीषुः, तस्मिन् अविजिगीषौ इति। कथम् आद्यूनशब्दस्य अविजिगीषुः इति अर्थः कुतः स्वीक्रियते चेत् कथयति दिवो विजिगीषायाम् इति एकं सूत्रं वर्तते, एवं खलु। तस्य सूत्रस्य अर्थः भवति दिवः उत्तरस्य यः निष्ठा तकारः भवति, निष्ठा नाम क्तप्रत्ययः क्तप्तुप्रत्ययश्च, तस्य नकारादेशः भवति अविजिगीषायाम् अर्थे, अविजिगीषार्थे गम्यमाने इति अष्टमाध्यायस्य द्वितीयपादस्य ऊनपञ्चाशं सूत्रं वर्तते। दिवः अविजिगीषायाम् इति। समीचीनं। तर्हि तत्र तदेव कथयति तन्नियमम् अनुसृत्य तत्र आद्यून् इति शब्दः सिद्ध्यति वस्तुतः। आङ् उपसर्गपूर्वकात् तत्र द्यूत इत्यत्र दीवधातोः क्तप्रत्ययः सति द्यूत इति भवति, तत्र तकारस्य नकारः आदेशः भवति अविजिगीषार्थे गम्यमाने इति भावः। तत्र कथयति व्याख्यातः दिवो विजिगीषायाम् इति, विजिगीषायामेव दिवोः निष्ठा नत्वविधानात् इति भावः। अविजिगीषार्थे गम्यमाने एव निष्ठा अर्थात् क्तप्रत्ययस्य तकारस्य नकारविधानं विधीयते, अतः आद्यून इति शब्दः सिद्ध्यति। अतः
अविजिगीषार्थः यदि न भवति तर्हि तु तत्र तकारस्य नकारादेशोऽपि न भवति। अतः अत्र अविजिगीषार्थः गम्यमानः वर्तते। अतः तादृशः अविजिगीषुः यदि इष्टः भवति, विवक्षितः भवति, तदा तत्र उदरशब्दात् तत्र ठक् प्रत्ययः भवति। कनः च अयम् अपवादः भवति इत्युक्तम्। समीचीनम् इति सूत्रार्थः एतावता ज्ञातः। उदाहरणे इतोपि स्पष्टीकरणं भविष्यति। तत्रोक्तं बुभुक्षया अत्यन्तपीडितः, उदरे प्रसितः औदरिकः इति। नाम एषः कश्चन जनः बुभुक्षया अत्यन्तपीडितः वर्तते, सोढुमेव न शक्नोति। बुभुक्षायां तस्य विजिगीषा नास्ति। नाम अहम् एतं बुभुक्षावेगम् अथवा बुभुक्षाबाधां जित्वा धैर्येण तिष्ठेयम्, बुभुक्षामपि स्ववशे कुर्याम् इति एतादृशी विजिगीषा अस्य बुभुक्षितस्य न वर्तते। एषः अविजिगीषुः वर्तते। अतः तत्र बुभुक्षया अत्यन्तं पीडितः यः अयं वर्तते, सः यदा उदरे प्रसितः भवति, प्रसितः नाम एतस्य अर्थः अस्माभिः पूर्वं दृष्टः, उत्सुकः नाम उदरे, नाम उदरस्य पूरणे वा अथवा उदरस्य तत्र परिमार्जनादिकं कर्तुं वा, उदरे हस्तचालनं कर्तुं वा, नाम अधुनैव मया भोक्तव्यम् अस्ति इति तथा रीत्या उद्युक्तः यः भवति, उत्सुकः यः भवति, भोक्तुं किमपि उत्सुकः भवति, सः तत्र औदरिकः इति भवति। तर्हि एतादृशे अर्थे अत्र उदर इत्यस्मात् शब्दात् ठक् प्रत्ययः भवति, तस्य इकादेशः भवति उदर इक, कित्वात् आदिवृद्धिः औदर इक, यस्येज् इत्यनेन रेफोत्तरवर्तिनः अकारस्य लोपः भवति, औदरिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति औदरिकः इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। तदेव व्याख्याता कथयति, क्षुधा पीडितः एव सन्, क्षुधा पीडितः इत्यत्र एकमेव पदं कर्तव्यं वा इति भाति। क्षुधया पीडितः, क्षुधा पीडितः, क्षुधा पीडितः एव सन् उदरपरिमार्जने, नाम तदेव उदरे हस्तसञ्चालने, प्रसितः नाम उत्सुकः, न तु मल्लयुद्धे विजिगीषया इत्यर्थः। न सः मल्लयुद्धे मया विजिगीषा सम्प्राप्तव्या इति कृत्वा उदरे हस्तचालनं न कुर्वन्नस्ति, परन्तु तस्य तु बुभुक्षायां वस्तुतः अविजिगीषा वर्तते। एवं खलु, नाम बुभुक्षायाः पुरतः अहमेव पराजितः अस्मि, सोढुं न शक्नोमि, मया भोक्तव्यमेव, तादृशः अयं जनः औदरिकः इत्युच्यते। विशिष्टः कश्चन विशिष्टार्थे अयं प्रयोगः वर्तते। समीचीनम्। एवं खलु, अग्रे तत्र प्रत्युदाह्रियते, मूले पश्यन्तु। आद्यूने किम् उदरकः इति। नाम आद्यूनार्थः कुतः उच्यते? उदरकः, तत्र उदरशब्दात् कनेव भवति, तस्य कः अर्थः? व्याख्याता कथयति, मल्लः इति शेषः, नाम मल्लः कश्चन, कुतः कथयति, सः हि युद्धे विजिगीषया उदरपरिमार्जनादौ उत्सुको भवति। खलु, मल्लयुद्धं यदा भवति तदा सः समग्रे शरीरे स्वहस्तं चालयति, उदरे अपि चालयति, जघनदेशे, पादे, पृष्ठे, तदा अपरं सः आह्वयते नाम युद्धाय तस्य आह्वानं करोति, आगच्छतु युद्धं कुर्मः इति। अतः सः यदि विवक्षितः, तस्य तु विजिगीषा वर्तते, न तु अविजिगीषा वर्तते।
अविजिगीषायामेव ठक्, विजिगीषायां तु कनेव भवति। अतः तत्र उदरकः मल्लः इति, तत्र उदरकः इति प्रयोगः साधनीयः। सम्यक्। तदाह उदरपरिमार्जनादौ प्रसक्त इति मूले उक्तमेव खलु। उदरं परिमार्जनादौ प्रसक्तः नाम विजिगीषया इति शेषः, नाम विजिगीषया प्रसक्तः भवति। उदरपरिमार्जनादौ विजिगीषया सह तत्र विद्यमानः भवति इति भावः। एवं खलु इति एतावान् विशेषः उदराट्ठगाद्योने इत्येतस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रम् अत्र पश्यामः। अग्रिमं च सूत्रं वर्तते एवं। सस्येन परिजातः इति सूत्रे तत्र द्वे पदे भवतः सस्येन इति तृतीयान्तं पदं भवति। तृतीयाविभक्तेः एकवचनान्तं भवति। परिजातः इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं च इदमपि पदं भवति, इदं पदं भवति। सम्यक्। प्रकृते आकृशादिभ्यः कन् इत्यस्मात् सूत्रात् कन् इत्यनुवर्तते। ततः अत्र तद्धितः प्रत्ययः परश्च तद्धिताः ज्ञाप्रातिपदिकात् समर्थानां प्रथमात् वा इत्येते च सर्वेपि अत्र सम्बध्यन्ते अधिकाराः। कथयति तृतीयान्तात् सस्यशब्दात् परिजातः इत्यर्थे सूत्रार्थः उच्यमानः वर्तते। नाम तृतीयान्तम् अत्र किमपि अपेक्षितं शब्दस्वरूपं, तस्मात् सस्यशब्दात्, सस्य इत्याख्यात् शब्दात् परिजातः इत्यर्थे, नाम परिजातः इत्यस्मिन् अर्थे कन् प्रत्ययः भवति, कन् प्रत्ययः स्यात् इति अर्थः तस्य। सम्यक्। अतः तत्र उदाहरणं साधनीयं वर्तते। तत्र मूले किमुक्तं तत् पश्यामः। कन् स्वर्यते न तु ठक्। व्याख्याता कथयति सन्निहितष्ठगेव कुतः नानुवर्तते इत्यतः आह। नाम कन् तु पूर्वं वर्तते, परन्तु सविधे अव्यवहितः यः वर्तते ठक्, उदराट्ठगाद्योने, सः कुतः न अत्र स्वीक्रियते। ततः प्राक्तनात् सूत्रात् तत्र नाम आकृशादिभ्यः कन् इत्यस्मात् सूत्रात् अत्र कन् कुतः स्वीक्रियमाणं वर्तते। एवं खलु कथयति कन् स्वर्यते न तु ठगिति। स्वर्यते नाम स्वरितः क्रियते इति भावः। एवं खलु कथयति स्वरितत्वप्रतिज्ञायां तु पाणिनीयपरम्परा एव प्रमाणम् इति। नाम प्रकृते आकर्षादिभ्यः कन् इत्यत्र कन् यः वर्तते सः एव स्वरितः दृश्यते अथवा भवति। तत्र उदराट्ठगाद्योने इत्यत्र यः तु कन् वर्तते सः कन् अत्र न भवति। नैव उदराट्ठगाद्योने इत्यत्र यः ठक्, अत्र कन्, अत्र ठक्, सः ठक् अत्र नानुवर्तते। कुतः? सः स्वरितः नास्ति। स्वरितः यः वर्तते सः कन् एव वर्तते। एवं किल। अतः स्वरिते नाम स्वरितः क्रियते। अतः स्वरितेनाधिकारः, स्वरितः यः सः एव च स्वकीयम् अधिकारं भजते। सम्यक्। व्याख्यात्रा उक्तं नाम कन्नेव स्वरितः वर्तते, ठक् स्वरितः न भवति इत्यत्र तु पाणिनीयपरम्परा एव प्रमाणं भवति। प्रतिज्ञानुनासिक्याः इत्यादिवत्। एवं स्वरितानामपि ज्ञानं पाणिनीयपरम्पराद्वारा एव अस्माभिः प्राप्तं भवति। स्वरितचिह्नानां भ्रष्टत्वात्, नाम तानि चिह्नानि अधुना न दृश्यन्ते इति कृत्वा। समीचीनम्। अग्रे कथयति सस्यशब्दो गुणवाचीति मूले उक्तं।
ततः पूर्वं किमुक्तं पश्यामः। कं स्वरेते न तु ठक् इत्युक्तं। ततः उक्तं सस्यशब्दः गुणवाची न तु धान्यवाची। सस्यशब्दः यः वर्तते सः गुणवाचकः भवति, धान्यवाचकः न भवति इति भावः। तर्हि तत्र अग्रे कथयति व्याख्याता। सस्यशब्दः नाम किं कथयति? सस्यशब्दः गुणवाची इति सत्यं मूले उक्तं खलु। तस्य व्याख्यानं किं कथयति? व्याख्यानमेव अत्र शरणं। नाम सस्यशब्दः यः वर्तते सः गुणवाचकः भवति, न तु क्षन्तव्यं, न तु धान्यवाचकः भवति इत्यत्र व्याख्यानमेव शरणं भवति। नाम प्रयोगं दृष्ट्वा प्रयोगानुसारं तत्र अर्थविशेषस्य सङ्गतेः आवश्यकताञ्च दृष्ट्वा अत्र एवं रीत्या अर्थः क्रियते इति भावः। नाम अत्र सस्यशब्दः यः भवति सः गुणवाचकः वर्तते, धान्यवाचकस्तु न वर्तते इति भावः। समीचीनं। तर्हि सूत्रस्य अर्थः कः कर्तव्यः इति चेत् तृतीयान्तात् सस्य इति शब्दात्, यतः सस्येन इति तृतीयान्तं खलु दृश्यते, अतः तृतीयान्तात् सस्य इति शब्दात् तत्र परिजातः नाम परितः उत्पन्नः इत्यस्मिन् अर्थे परिजात इति शब्दः वर्तते। तत्र नाम परितः नाम सर्वस्मात् पक्षात् यः उत्पन्नः इत्यस्मिन् अर्थे कन् प्रत्ययः भवति इति अर्थः सूत्रस्य भवति। अपि च सस्यशब्दः गुणवाचकः वर्तते, न तु तत्र नाम धान्यवाचकः तु नास्ति इति तत्र उक्तम्। अतः व्याख्याता इतोपि अग्रे इङ्गितं करोति शस्येन एति इति। मूले पश्यन्तु, शस्येन इति पाठान्तरं शस्येन इति तत्र अन्यः अपि पाठः दृश्यते। शस्येनेति इति, शस्येन इति, शस्येन एति इति न, शस्येनेति नाम शस्येन इत्यादि पाठः यः उच्यते तदपि द्रष्टव्यं। नाम शस्येन इति पाठान्तरं नाम सस्येन परिजातः इत्यपि सूत्रं दृश्यते, शस्येन परिजातः इत्यपि तालव्यशकारयुक्तमपि रूपं दृश्यते इति भावः। सम्यक्। अग्रे उच्यते सस्येन गुणत्वेन परिजातः सम्बन्धः सस्यकः साधुः इति। सस्येन अर्थात् गुणेन परिजातः, परिजातः नाम सम्बद्धः, तत्र परितः उत्पन्नः यः इति अर्थः पूर्वमुक्तः खलु, परन्तु अत्र एतादृशः अर्थः अपि वक्तुं शक्यते। सम्बद्धः नाम सस्येन परिजातः सम्बद्धः सस्यकः साधुः, नाम गुणेन एषः सम्बद्धः वर्तते साधुः, अतः अयं साधुः सस्यकः भवति इति भावः। व्याख्याता कथयति शंसुस्तुतौ इति धातोः कर्मणि यति शस्यशब्दः इति शस्यशब्दः स्तुत्यपर्यायः खलु इति उच्यते। स्तुत्यपर्यायः भवति, स्तुत्यार्थे भवति इति भावः। स्तुत्यश्च गुण एव इति भावः। नाम स्तुत्यः यः वर्तते सः एव अत्र नाम स्तुत्यत्वं यद् भवति सः एव अत्र गुणत्वेन गृह्यते इति भावः। समीचीनं। परिजात इत्यस्य विवरणं सम्बद्धः इति, परिजात इत्यस्य शब्दस्य विवरणं सम्बद्धः भवति मूले यदुक्तं वर्तते। तर्हि परितः उत्पन्नः इति साक्षात् अर्थः न, सम्बद्धः इति अर्थः परिजातशब्दस्य अत्र अवगन्तव्यः। परि उपसर्गपूर्वक तादृश अर्थस्य लाभो भवति अतः। समीचीनम्।
ततः तत्र अग्रे सूत्रम् अग्रिमं वर्तते। अंशंहारी इति सूत्रे द्वे पदे स्तः। अंशम् इति एकं पदं भवति, हारी इति च अपरं पदं भवति। अंशम् इति पदं द्वितीया विभक्तेः एकवचनान्तं भवति। हारी इति च पदं तत्र प्रथमा विभक्तेः एकवचनान्तं भवति। हारी इत्यत्र मूलप्रातिपदिकं भवति हारिन् इति। समीचीनं। ततः अत्र किं किम् अनुवर्तते तद् द्रष्टव्यम्। इति चेत् प्रकृते आकर्षादिभ्यः कन् इत्यस्मात् सूत्रात् कन् इत्यनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। ततः प्रकृते सूत्रार्थः कर्तव्यः। व्याख्यातारं पश्यन्तु। द्वितीयान्तात् अंशशब्दात् हारी इत्यर्थे कन् स्यात् इत्यर्थः। नाम हारी इत्यस्मिन् अर्थे कन् प्रत्ययः भवति। हरतीति हारी, णिनि प्रत्ययः भवति तत्र। सम्यक्। तत्र सूत्रार्थः ज्ञातः। व्याख्याता अग्रे उच्यते ननु कृद्योगषष्ठीप्रसङ्गात् अंशम् इति कथं द्वितीया। एवं खलु। कर्तृकर्मणोः कृते कृत् प्रत्ययः वर्तते, णिनि प्रत्ययः यः हृधातोः अत्र विहितः वर्तते। तर्हि कर्तृकर्मणोः कृते इत्यनेन सूत्रेण कृदन्तस्य अस्य हारि इत्येतस्य योगे अंशम् इति द्वितीया न स्यात्, तत्र षष्ठी स्यात्। अतः अंशस्य द्वितीया इति सूत्रं खलु वक्तव्यं। कथम् अंशं तत्र अंशस्य हारी इति सूत्रं वक्तव्यं। कथं तर्हि तत्र अंशं हारी इति उक्तम् इति प्रयोगः तत्र कथं व्यवहृतः। द्वितीयान्तः प्रयोगः कुतः उक्तः। एवं खलु। इत्यतः आवश्यकेणिनिः इति मूले पश्यन्तु। हारी इत्यावश्यकेणिनिः आवश्यकाधमर्ण्ययोर्णिनिः इति इत्यनेन इति शेषः। नाम तेन सूत्रेण अत्र णिनि प्रत्ययः आवश्यकार्थे भवति। ततः व्याख्याता कथयति षष्ठीना। मूले पश्यन्तु। एवं किल। अतएव तद्योगे षष्ठीना। आवश्यकार्थे अत्र णिनिः वर्तते, अतः तस्य योगे षष्ठीविभक्तिः अत्र न भवति। कुतः। अकेनोर्भविष्यदाधमर्ण्ययोः इति तन्निषेधादिति भावः। अकेनोर्भविष्यदाधमर्ण्ययोः इति च सूत्रम् अस्माभिः विस्तरेण कारकप्रकरणे पठितम्। अतः तेन सूत्रेण अत्र तन्निषेधः, तस्य निषेधः, तन्निषेधः नाम तस्याः निषेधः। तस्याः नाम कस्याः। षष्ठ्याः। एवं खलु। या च षष्ठी कर्तृकर्मणोः कृति इत्यनेन अत्र सम्प्राप्यमाणा आसीत्। सम्यक्। तत्र उक्तं नाम हारि इति आवश्यकेणिनिः अतएव तद्योगे षष्ठीना इति मूले तु इत्थमुच्यमानं वर्तते। नाम अतएव नाम कुतः। प्रयोगे नाम सूत्रे द्वितीयायाः प्रयोगसामर्थ्यात् इति मम भाति। व्याख्यात्रा तत्र अकेनोर्भविष्य, यद्यपि इन्नन्तत्वम् अत्र वर्तते सत्यम्। अतः अकेनोर्भविष्यदाधमर्ण्ययोः इत्यनेन तत्र कृद्योगषष्ठ्याः निषेधः प्रदर्शितः वर्तते। स तु अयं निषेधप्रकारस्तु तत्र मूले नोक्तः। मूले तु उक्तम् अतएव तद्योगे षष्ठीना खलु। आवश्यकार्थे अत्र णिनि प्रत्ययः वर्तते। णिनि प्रत्ययान्तत्वात् इन् प्रत्ययान्तत्वम् अस्य भवति इति कृत्वा तत्र नाम तत्र आवश्यकाधमर्ण्ययोर्णिनिः
यथा आवश्यकार्थे त्रणिनि प्रत्ययः विहितः इति कृत्वा अकेनोर्भविष्यदादनन्ययोः इत्यनेन सूत्रेण तत्र कृद्योगषष्ठ्याः निषेधः उच्यते। तावदेव। उदाहरणं प्रति प्रविशामः। उदाहरणं वर्तते अंशकोदायादः इत्यस्ति। तत्र परम्परया धनस्य यावान् भागः भवति तस्य भागस्य तावतः धनस्य यः सम्प्राप्तिं करोति तावद्धनं यः प्राप्नोति सः अंशकः भवति। तर्हि तत्र अंश इत्यस्मात् द्वितीयान्तात् तत्र अंशं प्राप्नोति इत्यस्मिन् अर्थे नैव अंशङ्घारि इत्यस्मिन् अर्थे तत्र प्रकृते कन् इति प्रत्ययः भवति। अतः अंशक ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति अंशकः इति प्रयोगः तत्र सिद्धः भवति। समीचीनम् इति एतावान् च विशेषः अस्मिन् सूत्रे भवति। इदानीं तत्र वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवं तन्त्रादचिरापहृते इति। सूत्रे प्रथमं पदं भवति तन्त्रात् इति। प्रकृते पञ्चमी विभक्तिः भवति। ततः द्वितीयं पदं भवति अचिरात्। तन्त्रात् अचिरापहृते नैव अचिरात् इति न भवति, अचिरापहृते इति भवति द्वितीयं पदं। सम्यक्। तत्र उक्तमेव नाम तन्त्रात् इत्यत्र पञ्चमी इति भवति। द्वितीयं पदं तन्त्रात् अचिरापहृते नैव तन्त्रात् इत्यत्र पञ्चमी अस्ति, अचिरापहृते इत्यत्र सप्तमी वर्तते। प्रकृते विग्रहः कथं कर्तव्यः इति चेत् तत्र तन्त्रम् इत्यस्य व्युत्पत्तिः कथमिति चेत् तन्त्र्यन्ते तन्तवः। तन्तवः नाम तदेव सूत्रविशेषः। तन्त्र्यन्ते नाम तन्त्रीक्रियन्ते। तन्त्र्यन्ते तन्तवः अनेन इति तन्त्रं। तन्तुवायशलाकाविशेषः यस्मात् तत् तन्त्रं भवति तस्मात् तन्त्रात्। तत्र न नाम अचिरापहृते इत्यस्य विग्रहः द्रष्टव्यः। न चिरः अचिरः न तत्पुरुषसमासः भवति। चिरशब्दश्च अत्र कालवाचकः भवति। एवं खलु। तर्हि अचिरः अपहृतस्य अचिरापहृतः तस्मिन् अचिरापहृते इति तत्र विग्रहः ज्ञातव्यः। पश्यामः तत्र व्याख्याता किं कथयति, परन्तु अत्र किं किम् अनुवर्तते तदपि द्रष्टव्यम्। आकर्षादिभ्यः कन् इत्यस्मात् सूत्रात् कन् इत्यनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते अधिकाराः अपि अत्र अन्तर्भवन्ति खलु। अचिरः अपहृतस्य इत्यत्र अचिरः नाम कालविशेषः। तत्र कालाः परिमाणिनः इत्यनेन समासः ज्ञेयः। सम्यक्। तत्र मूले उक्तं किं तन्त्रकः पटः इति उदाहृतं वर्तते। मूले तु साक्षात् उदाहरणमेव दत्तं वर्तते इति भावः। सूत्रार्थं पश्यामः। आदौ तन्त्रशब्दात् पञ्चम्यन्तात् अचिरापहृते अर्थे अचिरापहृतार्थः अत्र विवक्षितः। स च अर्थः उक्तः एव, तस्य विग्रहः उक्तमेव। कन् स्यात्, कन् इति प्रत्ययः भवति इत्यर्थः।
तत्र व्याख्याता इतोपि सरलीकृत्य विग्रहं कथयन्नस्ति। पश्यामः अस्माभिः कृते विग्रहे व्याख्यात्रा कृते विग्रहे च भेदः अस्ति वा न वा इति। आदौ कथयति तन्त्रं तन्तुवायशलाका इति। तन्त्रं नाम तन्तुवायशलाकाविशेषः। येन तन्तोः तत्र वयनं क्रियते, तन्तूनां वयनं क्रियते। अग्रे कथयति अचिरेण कालेन अपहृतः अचिरापहृतः इति। एवं खलु, तत्र अचिरापहृतः इति एकमेव पदम् अत्र वर्तते। अचि इति पृथक् अथवा रापहृतः इति पृथक् इति नास्ति। अचिरेण कालेन अपहृतः अचिरापहृतः तृतीया तत्पुरुषसमासः, अचिरेण अपहृतः तृतीया तत्पुरुषसमासः अत्र एतेन गृहीतः। सम्यक् युज्यते। कथयति कालाः परिमाणिना इत्यनेन समासः भवति। अत्र अचिरेण कालेन अपहृतः नाम अचिरेण अपहृतः इत्यत्र कालाः परिमाणिना नाम कालवाचकः परिमाणिना परिमाणवाचकेन शब्देन सह समस्यते इति समासप्रकरणे अस्माभिः विस्तरेण पठितं। सम्यक्। तर्हि तत्र उदाह्रियते, मूले पश्यन्तु किं तन्त्रकः पटः प्रत्यग्रह इत्यर्थः। अयं पटः तन्त्रकः वर्तते, अतः तन्त्र इति शब्दात् अत्र तदेव कन् प्रत्ययः भवति। कनि सति तन्त्रक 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 इति रूपं सिद्धं भवति। तदेव नाम तत्र तन्त्रे नाम प्रत्यग्रह इत्यर्थः। नाम प्रत्यग्रह इति अर्थः तत्र कृतः वर्तते। नाम तस्य निर्माणानन्तरं सद्यः एव तत्र तन्त्रविशेषः यः वर्तते तस्मात् तन्त्रविशेषात् पृथक्कृत्य यः पटः स्थापितः वर्तते तादृशः तन्त्रकः एषः पटः। यतः अचिरापहृते इति तत्र उक्तम्। खलु अचिरेण कालेन अपहृतः एवं किल। नाम अपहृतः नाम तस्मात् अचिरेण कालेन निष्कासितः, नाम तन्त्रके निर्माणं तस्य प्रचलति स्म, अधुनैव तथा स्वीकृत्य स्थापितः वर्तते यः पटः, सः पटः तन्त्रकः पटः भवति इति अत्र अवगन्तव्यम्। सम्यक्। ततः तत्र आम् अस्मिन् सूत्रे अस्मिन् उदाहरणे च एतावानेव विशेषः भवति। प्रत्यग्रह इत्यस्य स एव अर्थः, नाम अधुनैव यन्त्रात् स्वीकृत्य स्थापितः वर्तते, सद्यः एव अस्य अचिरेण एव अस्य निर्माणं सम्पन्नं वर्तते इति भावः। अग्रिमं सूत्रम् अधुना वयं पश्यामः। तच्च भवति एवं ब्राह्मणकोषणीके, पुनः पठामि, ब्राह्मणकोषणिके संज्ञायाम् इति। सूत्रे द्वे पदे भवतः ब्राह्मणकोषणिके इति एकं पदं भवति, संज्ञायाम् इति द्वितीयं पदं भवति। समीचीनम्। अत्र ब्राह्मणकश्च उष्णिका च ब्राह्मणकोषणिके एवं रीत्या इतरेतरयोगद्वन्द्वः अत्र अवगन्तव्यः। ततश्च संज्ञायाम् इति सप्तम्यन्तं पदं तत्र अस्ति। सम्यक्। प्रकृतसूत्रं प्रति आकर्षादिभ्यः कन्नित्यस्मात् सूत्रात् कन्नित्यनो वर्तते, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र भवन्ति, अन्तर्भवन्ति। सूत्रार्थं पश्यन्तु। व्याख्यात्रा अस्ति सूत्रार्थः उच्यमानः। किं कथयति? आयुधजीविविषयब्राह्मणशब्दात्, तादृशब्राह्मणशब्दः यः यस्य विषयः आयुधजीवित्वं भवति, आयुधेन जीवन्ति अथवा जीवति यः ब्राह्मणः अथवा यः ब्राह्मणसमुदायः, तादृशशब्दात् प्रथमान्तात् अस्मिन् इत्यर्थे
कन्निपातितः इत्यर्थः। नाम शब्दद्वयेपि नाम कन् प्रत्ययान्तयोः निपातनं सूत्रे कृतं वर्तते। कन्निपातितः, अतः तत्र उदाह्रियते। किं पश्यन्तु, आयुधजीविनः ब्राह्मणाः यस्मिन् देशे सः ब्राह्मणकः, सः देशः ब्राह्मणकः देशः भवति इति भावः। ब्राह्मण इति शब्दात् तद् कनि सति ब्राह्मणकः इति शब्दः अत्र साधितः। नाम आयुधजीविनः ब्राह्मणः यस्मिन् देशे इति अर्थः कुतः नाम कश्चन देशः तत्र आयुधैः जीवन्ति ब्राह्मणाः इति तान् एव वदामः। नाम तेषामेव एषा काचित् संज्ञा वर्तते, अतः संज्ञात्वं तत्र गम्यमानं भवति। अतः सोऽयं देशः ब्राह्मणकः देशः भवति इति एकम् उदाहरणं। द्वितीयम् उदाहरणं नाम द्वितीयः शब्दः यः उष्णिका इति शब्दः निपातितः, तत्र व्याख्याता इङ्गितं करोति। अल्पान्नशब्दस्य इति मूले पश्यन्तु, अल्पम् अन्नं यस्यां सा उष्णिका यवागुः इति। अग्रे उक्तम् अल्पान्नशब्दस्य उष्णादेशः निपात्यते। नाम अल्पान्न इति समग्रस्य शब्दस्य स्थाने उष्ण इति आदेशः अत्र निपातितः भवति। एवं खलु, तदेव व्याख्याता तत्र कथ्यते। अल्पान्नशब्दात् प्रथमान्तात् अस्मिन् इत्यर्थे कन् प्रत्ययः, कन् इति प्रत्ययः भवति इति भावः। अग्रे उक्तं प्रकृतेः उष्णादेशश्च, प्रकृतिः या वर्तते तस्याः स्थाने उष्णा इति आदेशः भवति। तर्हि उष्णा का इत्थं च तत्र भवति उष्णिका। एवं खलु, स्त्रियां तत्र उष्णिका इति रूपं सिद्धं भवति। उष्णिका यवागुः, यतः यवागुः इति स्त्रीलिङ्गे भवति इति भावः। नाम अल्पान्नशब्दस्य उष्णादेशः निपात्यते। तर्हि एषा या यवागुः वर्तते सा यवागुः अल्पान्नयुक्ता वर्तते। नाम अत्र अन्नभागः न्यूनः वर्तते, रसभागः अधिकः वर्तते इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रे च सूत्रं वर्तते एवं, शीतोष्णाभ्यां कारिणि इति। सूत्रे द्वे पदे स्तः शीतोष्णाभ्याम् इत्येकं, कारिणि इति च अपरम्। तत्र शीतं च उष्णं च, शीतोष्णे तयोः तत्र नाम ताभ्यां शीतोष्णाभ्याम् इतरेतरयोगद्वन्द्वसमासः अत्र भवति। कारिणि, कारिन् इति इन् प्रत्ययान्तस्य तत्र सप्तम्यन्तं, सप्तमीविभक्तेः एकवचने कारिणि इति प्रयोगः भवति। समीचीनम्। प्रकृते तत्र आकर्षादिभ्यः कन्नित्यस्मात् सूत्रात् कन्नित्यनुवर्तते। तद्धिताः न्याप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः तत्र अनुवर्तन्ते। समीचीनम्। ततश्च तत्र सूत्रस्य अर्थः आदौ द्रष्टव्यः वर्तते। सूत्रस्य अर्थः कः इति चेत् तत्र व्याख्यातारं पश्यामः। शीतम् इव शीतं, शीतम् इव शीतं भवति मन्दम् इत्यर्थः। उष्णम् इव उष्णं शीघ्रम् इत्यर्थः। नाम शीतम् इव इत्यस्मिन् अर्थे शीत इति शब्दः प्रयुज्यते लक्षणया। उष्णम् इव इत्यस्मिन् अर्थे उष्ण इति शब्दः प्रयुज्यते लक्षणया। तर्हि शीतं, परन्तु शीतम् इत्यस्य अर्थः अत्र मन्दम् इति स्वीक्रियते। उष्णम् इत्यस्य अर्थः शीघ्रम् इति स्वीक्रियते, तदपि लक्षणया।
अग्रे इदानीम् अर्थः उच्यते। शीतोष्णशब्दयोः अर्थस्पष्टतां कृत्वा तदनन्तरं सूत्रार्थं कथयन्नस्ति व्याख्याता। आभ्यां क्रियाविशेषणाभ्यां क्रियाविशेषणभूतौ एतौ प्रयोगौ भवतः। आभ्यां क्रियाविशेषणाभ्यां द्वितीयान्ताभ्यां किमन्ताभ्यां द्वितीयान्ताभ्यां कन् स्यादित्यर्थः। कन् इति प्रत्ययः भवति इति भावः। समीचीनम्। तत्र शीतं करोति इति शीतकः अलसः, उष्णं करोति इति उष्णकः शीघ्रकारी इति उदाहरणद्वयं तत्र मूले उक्तं वर्तते। तत्र व्याख्याता कथयति यः आशु कर्तव्यान् अर्थान् चिरेण करोति सः शीतकः इत्युच्यते। एवं खलु आशु नाम झटिति शीघ्रं यानि कर्तव्यानि अथवा कार्याणि अथवा कर्तव्याः ये शीघ्रम् अर्थाः तान् चिरेण अर्थात् विलम्बेन करोति सः शीतकः भवति। यस्तु अनाशु कर्तव्यान् आश्वेव करोति नाम झटिति यानि कार्याणि न कर्तव्यानि तथापि झटिति करोति, आश्वेव करोति, आशु नाम झटित्येव करोति सः उष्णकः इत्युच्यते इति भाष्ये, नाम भाष्ये एवं रीत्या उक्तं वर्तते इति भावः। तत्र प्रान्तीयभाषासु अपि कथयामः खलु यः अलस इव भवति, अरे तू तो ठंडा ही है, या झटिति तैव्रेण करोति, सः उसमें तो बहुत गर्मी है इति वदन्ति, एवं खलु। अतः सा परिपाटी संस्कृते अपि वर्तते, पश्यन्तु। अतः संस्कृतात् अत्र सा परिपाटी व्यवहारे आगता। अग्रे कथयति व्याख्याता संज्ञायाम् इत्यनुवृत्तेः अयमर्थः लभ्यते, नाम संज्ञायां गम्यमानायाम् एतादृशः अर्थः तत्र लभ्यते इति कैयटः कथयति। महाभाष्ये तु यदुक्तं तत् साक्षादेव अत्र प्रस्तुतमेव। तदाह शीतको लसः उष्णकः शीघ्रकारी इति च। तर्हि शीतशब्दात् तत्र कन्, उष्णशब्दादपि कन्, शीतकः उष्णकः इति रूपद्वयमत्र सिद्धं भवति। समीचीनम्। ततः अग्रे तत्र नाम अस्मिन् सूत्रे एतावानेव विशेषः अत्र अस्ति। अग्रिमं सूत्रम् अधुना पश्यामः। अग्रे सूत्रं वर्तते अधिकं तावदेव। अस्मिन् सूत्रे एकमेव पदं भवति, प्रथमान्तं चेदं पदं भवति। आकर्षादिभ्यः कन् इत्यस्मात् सूत्रात् कन् इत्यनेन वर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति अध्यारूढशब्दादिति। मूले पश्यन्तु, अध्यारूढशब्दात् कन् उत्तरपदलोपश्च, नाम अध्यारूढ अध्यारूढ इत्यस्मात् शब्दात् कन् प्रत्ययः अत्र विधीयते, अपि च उत्तरपदस्य लोपः च निपात्यते। नाम सिद्धशब्दः एव अधिकशब्दः साक्षात् अत्र साधयित्वा अत्र उक्तः वर्तते इति भावः। तर्हि अध्यारूढ कनः का अवशिष्यते, आरूढ इत्यस्य लोपः भवति, अधिक पूर्वरूपम् अधिकम् इति रूपं सिद्धं भवति। तत्र व्याख्याता कथयति व्युत्पादनमात्रमिदं, नाम अधिक इति शब्दस्य व्युत्पादनाय इदम् उक्तं मूले। शुद्धरूढः एव अयम् इति बोध्यं, नाम अयं शब्दः तु शुद्धरूढः नाम साक्षात् सूत्रे पठितः, रूढ्या एव लभ्यते वस्तुतः। व्युत्पादनं तु अत्र सामान्यतया क्रियते, वस्तुतः व्युत्पादनस्य अपेक्षा नास्ति। शुद्धतया रूढः एव अयं शब्दः वर्तते इति भावः तत्र वर्तते। यद्यपि रूढशब्दाः ये भवन्ति वयं तेषामपि व्युत्पादनाय यतामहे खलु, अतः तादृशः यत्नः एव अत्र मूले ग्रन्थकारेण कृतः। अध्यारूढशब्दात् कन् इति प्रत्ययः उत्तरपदलोपश्च अत्र निपातितः वर्तते इति भावः। अध्यारूढशब्दः तदेव, नाम आधिक्यार्थे एव प्रयुज्यते इति भावः। एतावान् विशेषः अस्मिन् अधिकम् इति सूत्रे भवति।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु मत्वर्थीयप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।